स्नानं स्थापयामि। ॐ अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते तिरुरुद्ररूपेभ्यः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् नमः। ॐ अन्नाभिषेक स्नानं स्थापयामि। ॐ नमः शिवाय नमः। ओम अन्नाभिषेक स्नानं स्थापयामि। ओम अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते तिरुरुद्ररूपेभ्यः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र। ओम अन्नाभिषेक स्नानं स्थापयामि। ओम नमः शिवाय नमः। ओम अन्नाभिषेक स्नानं स्थापयामि। ओम अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते तिरुरुद्ररूपेभ्यः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र। निजंगा నేను అటేక స్నానం ద్రాపయామి. ఓం నమః శివాయ నమః. ఓం శాంతి శాంతి.